व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशघप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अन्यः साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रचलति। तत्रादौ भूते इति सूत्रस्य व्याख्यानम् अद्य भवति। भूते इति सूत्रात् प्राक् प्रथमाध्याये प्रथमपादे द्वितीयपादे च यानि यानि सूत्राणि समागतानि प्रत्ययविधायकानि तानि सर्वाणि त्रिष्वपि कालेषु भवन्ति इति काशिकाकारेण प्रतिपादितम् आसीत्। एतत् सूत्रं यद्वर्तते अधिकारसूत्रम्, एतस्य अधिकारे समागतानि सूत्राणि प्रत्ययविधायकानि भूतकाले प्रत्ययस्य विधानं कुर्वन्ति। भूते इति सूत्रं यद्वर्तते तस्य किं तात्पर्यम् इति विषये काशिकाकारः लिखति। भूते इत्यधिकारः वर्तमाने लट् इति यावत्। वर्तमाने लट् इति सूत्रात् प्राक् भूते इत्यस्य अधिकारः वर्तते। तेन यदितः ऊर्ध्वम् अनुक्रमिष्यामः भूते इत्येवं तद्वेदितव्यम्। फलतः भूते इत्यस्मात् सूत्रात् अनन्तरं यानि यानि प्रत्यय विधायकानि सूत्राणि पठितानि तानि सर्वाणि भूते एव प्रत्ययं विदधति। एवं एतस्य तात्पर्यं वर्तते। धात्वाधिकाराच्च धात्वर्थे भूते इति विज्ञायते। तो हि धातु इत्यधिकारः भवति। धातु इत्यधिकारः तृतीयाध्याय परिसमाप्तेः वर्तते। प्रथम पादे धातु इति सूत्रं पठितं वर्तते। तथा आरभ्य अध्याय समाप्तिं यावत् एतस्य धातु इत्यस्य अधिकारः वर्तते। अत्र कालः यः वर्तते सः धात्वर्थत्वेन प्रतीयते। अतएव अत्र उच्यते धात्वाधिकाराच्च धात्वर्थे भूते इति निपात्यते। वक्षति आगे अत्र अग्रे तत्र सूत्रं वर्तते कर्णे यजा। तत्र उदाहरणं वर्तते अग्निष्टोमेन इष्टवान् अग्निष्टोमयाजी। अत्र कर्णे उपपदे यज् धातोः अत्र णिनि प्रत्ययः भवति। स च अर्थः अत्र भूते वर्तते, भूतकाले। अतएव अत्र सो अग्निष्टोमेन इष्टवान् अग्निष्टोमयाजी एवं भूतानि। अत्र इष्टवान् इत्यत्र यज् धातोः अत्र तवतु प्रत्ययः। अग्निष्टोमयाजी इत्यत्र कर्णे यजः इत्यनेन अत्र णिनि प्रत्ययः। एवं एतेषां विचारः वर्तते। यत्र भूते इत्यस्य योगः न वर्तते तत्र तानि सूत्राणि अर्थात् कर्णे यजः प्रभृतीनि सूत्राणि तस्मात् धातोः तत्र प्रत्ययस्य विधानं न कुर्वन्ति।
अतएव अत्र काशिक कारण लिखितम् भूते इति किम् अग्निष्टोमेन यजते। यजते इत्यनेन वर्तमान कालः उपलक्ष्यते, फलतः अत्र न भवति। यथा अग्निष्टोमेन इष्टवान् इत्यत्र भूतकालः परिलक्ष्यते तवत् इति प्रत्ययेन अतः अग्निष्टोमयाजी इति भवति अत्र। एवं भूतः विचारः अत्र समागतः काशिक ग्रन्थे भूते इति सूत्रे। अत्र भाष्यकारः अत्र विचारयति भूते भूत इत्युच्यते। तत्र प्रश्नः भवति कस्मिन् भूते, कस्मिन् भूते इति प्रश्नः कथं वर्तते, एतस्य तात्पर्यं किमस्ति। यतोहि सामान्येन भूतकालः वर्तते यस्य स्वसत्ता व्यपवृत्ता संपन्ना तत्सर्वं भूतशब्देन उच्यते। तर्हि अत्र प्रसिद्धस्य भूतार्थकस्य भूतशब्दस्य यः प्रयोगः वर्तते भूते इति, तर्हि कस्मिन् भूते इति प्रश्नः कथं भवति। सामान्यतः ज्ञातं वर्तते। तत्परिज्ञानाय कैयटः अवतरणं दत्ते। तत्र विशेष ज्ञानाय पृच्छति इति। एतस्य समाधानं वदति भाष्यकारः काले, भूते काले इत्यर्थः। एतस्य व्याख्यानं कैयटः विदधाति तस्ये भूतादि शब्दवाच्यत्वेन सुप्रसिद्धत्वात्। अर्थात काल शब्द भूत भविष्यत् वर्तमान आदि शब्दवाच्यत्वेन सुप्रसिद्धः वर्तते। अतः एतम् अत्र काले इति कथितम्। अत्र केचित् नित्यं कालं पदार्थानाम् अनुज्ञा प्रतिबन्धाभ्यां स्थित्युत्पत्ति प्रलय हेतुम् आचक्षते। केचन इत्थं समदधति यत् नित्यं कालं पदार्थानां कालः नित्यः वर्तते। कथं ज्ञायते? अनुज्ञा प्रतिबन्धाभ्यां तत्र ज्ञायते। अनुज्ञा इत्यस्य बन्धार्थ तत्र बन्धार्थाभ्याम् इति अत्र कथितं वर्तते। अनुज्ञा प्रतिबन्धः अत्र तथैव अत्र कथितः वर्तते। अनुज्ञा प्रतिबन्धाभ्याम्। अस्य तात्पर्यम् आह नागेशः तद्रूपाभ्याम् अर्थाभ्याम् इत्यर्थः। अनुज्ञा प्रतिबन्ध रूप रूपाभ्याम् अर्थाभ्याम्। तत्र अनुज्ञा स्थित्युत्पत्तिः हेतुः, प्रतिबन्धेन प्रलय हेतुः गम्यते। इत्थम् एतस्य कैयटग्रन्थस्य व्याख्यानं नागेशः करोति। तत्र संसर्गि सूर्यादि क्रियाभेदाश्रयः माशादिभेदव्यवहारः भूतादि व्यपदेशश्च। संसर्गी सूर्यादि क्रियाभेदाश्रयः। संसर्गी यः सूर्यः तस्य सूर्यादेः क्रिया तत्र परिचरणं संसर्गी सूर्यादि क्रिया भेदाश्रयः भवति। सः मासादि व्यवहारं लभते। तदेव मासादि भेद व्यवहारः भूतादि व्यपदेशश्च। भूतादि काले अपि व्यपदेशकः ज्ञापकः भवति। अन्ये तु प्रसिद्ध परिमाण क्रिया सूर्यादि कर्तृका अप्रसिद्ध परिमाणायाः क्रियायाः परिच्छेदाय उपात्ता अहरादि व्यपदेशा काल इत्याहुः। अन्ये तस्य विषये समाधानं कुर्वन्ति। प्रसिद्ध परिमाण क्रिया, प्रसिद्धया परिमाण क्रिया कथं भूता सा क्रिया? सूर्यादि कर्तृका अप्रसिद्ध परिमाणायाः क्रियायाः परिच्छेदाय उपात्ता।
सूर्यादि कर्तृका या अप्रसिद्ध परिणामायाः क्रियायाः परिच्छेदाय उपात्ताः अहरादि व्यपदेश्याः अहारात्रि प्रहर इत्यादि शब्दैः कथिता सा क्रिया अप्रसिद्ध परिमाणायाः एवं भूता क्रिया वर्तते। यस्य परिमाणं तत्र प्रसिद्धं नास्ति। अप्रसिद्ध प्रसिद्धं परिमाणं यस्याः सा अप्रसिद्ध परिमाणा तस्याः प्रसिद्ध परिमाणायाः क्रियायाः परिच्छेदाय पृथक्तया ज्ञानाय उपात्ताः के उपात्ताः अहरादि व्यपदेशाः अहरादि अहः रात्रिः अह दिनम् आदिपदे रात्रेः ग्रहणं भवति। अहर्दिव व्यपदेश इत्यर्थः। सः कालः इत्याहु कालः कथ्यते। एवं काल विषये ज्ञानं कैयटेन अत्र समाहितम्। अत्र उच्यते भाष्यकारः न वै कालाधिकारोऽस्ति। कालस्य अधिकारः न भवितुमर्हति। कथं ततश्च सामान्य शब्दस्य विशेष अवस्थानं न लभ्यते। सामान्य शब्दस्य विशेष अवस्थानं न भवितुमर्हति। अतः कालस्य अधिकारः न सम्भवः। तद्विषये भाष्यकारः कथयति एवं तर्हि धातोः इति वर्तते। धातौ भूते एवं अर्थः तस्य भविष्यति। कथम् एवम् अर्थः भविष्यति? तदा भाष्यकारः समाददाति धातुर्वै शब्दः। धातु इति एकः शब्दः। न च शब्दस्य भूत भविष्यत् वर्तमानः सम्भवो भवति। धातुः अपि एकः शब्दः। तो शब्दस्य भूत भविष्यत् वर्तमानता याः सम्भवः नास्ति न तत्र भवितुमर्हति। शब्दः तत्र भूतकाले भवेत् वर्तमानकाले भवेत् तस्य ज्ञानं कथं भवितुमर्हति? एतस्य विषये प्रदीपकारः प्रतिपादयति न च शब्दस्य भूत भविष्यत् वर्तमानतायाः सम्भवः इति विषये शब्दस्य अर्थे गुणाभावात्। शब्दस्य अर्थे गुणाभावः। गुणाभावात् गुणस्य विशेषण संबन्धः योग्यत्वात्। गुणस्य यद् गुणं वर्तते तत्र विशेषण संबन्धः न भवितुमर्हति। विशेषण संबन्धः योग्यत्वात्। अनित्यत्वात् नित्यत्वात् नित्यमपि वर्तते। अतः शब्दस्य अनित्यत्वेपि भूतात् प्रत्यय विधान संभवात्। तो शब्दस्य अनित्यत्वेपि यद्यपि शब्दः नित्यः इति वैयाकरण सिद्धान्तः तथापि अत्र अन्यमतम् आलम्ब्य शब्दस्य अनित्यत्वेपि अपिनः नित्यत्वमपि गम्यते। भूतात् प्रत्यय विधान संभवात्। भूतात् भूतवाचकात् कालात् भूतकालवाचकात् शब्दात् प्रत्यय विधान असंभवात्। उच्चरितत्व लक्षण भूताश्रयत्वे च विशेषण वैयर्थ्यात्। उच्चरितत्व लक्षण भूतत्वाश्रये। उच्चरितत्व लक्षण भूतत्वाश्रये च अर्थात उच्चारणाय क्रिया शब्दस्य। तो शब्दस्य उच्चारणं सम्पन्नं तदा भूतत्वं जातं। शब्दस्य उच्चारणं सम्पद्यते तदा वर्तमानकालस्य शब्दस्य उच्चारणं भविष्यति भविष्यत्कालस्य। एवं तत्र उच्चारण विधान असंभवात् उच्चरितत्व लक्षण भूताश्रये च विशेषण वैयर्थ्यात् एवं रूपेण एतस्य तात्पर्यं कैयटः कथितवान्। अत्र नागेशभट्टः गुणस्य इति प्रतीकमादाय कथयति। गुणस्य विशेषण संबंधायोगत्वात् नित्यत्वाद् वा शब्दस्य अनित्यत्वेपि। तस्मिन् विषये
नित्यत्वाद्वा इति तत्र कथयति भूतादि व्यवहार योग्यत्वं दर्शयति नित्यत्वात् यथा नित्येषु कालका योगः नित्य विषये काल संबंधः न भवति अतः भूत भविष्यत् व्यवहारात्वा योग्यत्वं भवति तत्र इति तात्पर्यं कथयति वैयर्थ्यात् इति अनुच्चरितात् प्रत्यय विधेयर समवाति भावः यः अनुच्चरितः भवति तस्य प्रत्यय विधिः न भवतु एवं एतस्य विषये व्याख्यानं भवति अग्रे तावत् भाष्यकारः कथयति शब्दे असंभवात् अर्थे कार्यं विज्ञास्यते शब्दे तत्र कार्यस्य विधानं तथा न भवितुमर्हति का तत्र शब्दे असंभवात् अर्थे कार्यं विज्ञास्यते अर्थे तत्र कार्यं ज्ञास्यामः प्रश्नः भवति अत्र यः धातुशब्दः वर्तते धातुशब्दस्य धात्वर्थः कः भवति कः पुनः धात्वर्थः उच्यते क्रिया धात्वर्थः क्रियायां भूतायां यदा क्रिया भूतकालिकी स्यात् तदा तस्मात् धातोः अत्र प्रत्ययः भवति एवं यद्देवं निष्ठायाम इतरेतर आश्रयत्वात् अप्रसिद्धिः अत्र क्रियायां भूतायाम इति यत् व्याख्यानं वर्तते तस्मिन् विषये भाष्यग्रन्थे क्रियायां भूतायाम इत्यस्य तात्पर्यं किमस्ति इति विषये उद्योतकारः कथयति तस्यां भूतत्वं च वर्तमान ध्वंस प्रतियोगी कालवृत्तित्वं तत्र भूतत्वं कीदृशं वर्तमान ध्वंस प्रतियोगी कालवृत्तित्वम् इति तत्र भूतत्वम् अत्र पुनः अग्रे भवति यद्येवं निष्ठायाम इतरेतरस्यात्वात् अप्रसिद्धिः यदा इत्थं भवान् ब्रवीति यत् शब्दे असंभव अर्थे कार्यं विज्ञास्यते किं पुनः अर्थः धात्वर्थः धात्वर्थः का क्रिया क्रियायां भूतायां धात्वर्थः निष्पद्यते तत्र विषये उच्यते निष्ठायाम इतरेतराश्रयत्वात् अप्रसिद्धिः स्यात् निष्ठा विषये इतरेतराश्रयत्वं स्यात् अतः निष्ठा प्रत्ययस्य अप्रसिद्धिः स्यात् इतरेतराश्रयत्वात् प्रश्नः भवति कथम इतरेतराश्रयता सिद्ध्यति का इतरेतराश्रयता भूतकालेन शब्देन अयं निर्देशः क्रियते भूतकालेन शब्देन अयं निर्देशः भवति यद् भूते अत्रक्ता प्रत्ययः यदा निर्देशः कालस्य संजातः निर्देशोत्तर कालं च भूतकालता भवति तदितरेतराश्रयत्वं भवति भूतकालेन अयं शब्द निर्देश क्रियते निर्देशोत्तर काले च भूतकालता एवं इतरत्राश्रयता भविष्यति इतरेतराश्रयाणि कार्याणि न प्रकल्पन्ते अननुष्या दोषेण ग्रस्तः शिवः कार्यं न करिष्यति तदा एतस्मिन् विषये उच्यते भूतकालेन अयं शब्देन निर्देशः क्रियते निर्दोषोत्तर कालं च भूतकालता तदितरेतराश्रयं भवति इतरेतराणि कार्याणि न प्रकल्पन्ते एवं इतरेतराश्रयस्य दोषस्य सत्त्वात् अत्र कार्यं किमपि न भवेत् एतदर्थं तु समाधानत्वेन भाष्यकारः वार्तिककार माध्यमेन वक्ति अव्यय निर्देशात् सिद्धम् अव्ययवता शब्देन निर्देशः करिष्यते अव्यवता शब्देन अव्यय निर्देशः अत्र वार्तिके यत् अव्यय पदं तत् अर्ष आद्यजन्तम् अव्ययम् अस्ति अस्मि तत् अव्ययम् अतः अव्ययवता अव्ययात् अव्ययात् अर्थात
अव्ययवता शब्दे निर्देशः करिष्यते अवर्तमाने अभविष्यति। अर्थात यत्र वर्तमान कालत्वं नास्ति यत्र भविष्यत् कालं नास्ति परिणामतः तत् भूतकालमेव भवति। एवं अवर्तमाने भविष्यति इत्यस्य क्रियते। स तर्हि अव्ययवता शब्दे निर्देशः कर्तव्यः सर्वत्र। अव्ययवता शब्देन सर्वत्र निर्देशः करणीयः वा? प्रश्नः भवति उच्यते न कर्तव्यः। अव्ययम् एष भूत शब्दः। भूत शब्दः भूते शब्दः अव्ययमेव। भूते यः शब्दः स अव्ययमेव भवति। नैषा भवतेर्निष्ठा। एवं अत्र उच्यते अव्ययमेष भूत शब्दः नैषा भवतेर्निष्ठा। अत्र नैषा भवतेर्निष्ठा अत्र अव्ययमेव भूत अत्र भूत शब्दः अव्ययमेव वर्तते। अत्र नैषा भवतेर्निष्ठा अर्थात भूधातोः क्ता प्रत्येकते कृते सति निष्पन्नः अत्र भूत शब्दः नास्ति। अपितु एष भूत शब्दः अव्ययमेव वर्तते। भूते इत्यत्र शब्दः भूते इति शब्दः अव्ययमेव वर्तते। भूधातोक्ता प्रत्यय कृते सति यः भूत शब्दः सिद्धति स भूत शब्दः अत्र नास्ति इति पच्चार्यते। प्रश्नः भवति अव्यये यस्य पाठः तस्यैव अव्यय इति संज्ञा भवितुमर्हति। एतस्य भूते इति शब्दस्य क्वचिदपि अव्ययगणे अर्थात न तो स्वरादिगणे पाठः न तो चादिगणे पाठः न च क्वचित् अन्यत्र गणेषु पाठः तर्हि अयं भूतस्य भूते इति शब्दः कथम् अव्ययं भवति इति विषये अत्र भाष्यकारः समादधाति। उपसर्ग विभक्ति स्वर प्रतिरूपकाश्च निपाताः भवन्ति इति निपात संज्ञा। उपसर्ग विभक्ति स्वर प्रतिरूपकाः यत्र उपसर्गः पितादृशः स्वकीय व्याकरण सिद्धांत का है। एवं अत्र विषये प्रतिपादयति यह कथम अव्ययं भवति। अतएव अत्र अयं निपातः निपात संज्ञकः फलतः निपातः यः भवति तस्य अव्यय संज्ञा भवति स्वरादि निपातम् अव्ययम् इति सूत्रम् उल्लिखितं वर्तते। अथापि भवतेर्निष्ठा पुनः अत्र निष्ठा पक्षः भवतु नाम भूधातोः ता प्रत्यय कृते सति भूत इति शब्दः निष्पद्यते। एवमपि अव्ययम् एव एवं कृत्वापि तत् अव्ययं भवितुमर्हति। कथं न व्ययेति तदव्ययम् यत्र यः शब्दः विकारं नैव प्राप्नोति तत् अव्यय सः अव्यय शब्दः भवति। क्व पुनर्नव्येति अत्र नव्येति इति अव्ययः भवति। कथं पुनः सः तत्र नव्येति उच्यते। एतौ काल विशेषौ भविष्य वर्तमानौ स्वभावतः भूते एव वर्तते। एतौ काल विशेषौ भविष्यत् वर्तमानौ स्वभावतः भूते एव वर्तते। कथं भूते वर्तते? यदा वर्तमान कालः समाप्यते तद्भूतं भवति। एवमेव भविष्यत् काल विषये तथैव चिन्तनं। यः कालः वर्तमानत्वेन नैव जातः स कालः भविष्यत् कालत्वेन वर्तते। अर्थैव वर्तमान काल ध्वंस प्रतियोगी भूतः वर्तमान काल प्रागभाव प्रतियोगी भविष्यत् एवं अत्र ज्ञायते।
तो एतो काल विशेषो भविष्यद वर्तमानौ स्वभावतः भूते एव वर्तते, भूते एव वर्तते। एवं अत्र एतद् विषये कैयटः व्याख्याति न शास्त्रीयम् अव्ययत्वम् अभिप्रेतम् किं तर्हि नित्यम्। अत्र अव्ययम् इति शब्दः पारिभाषिकस्य अव्ययस्य बोधकः नास्ति, अपितु नित्यम् इत्यस्य बोधकः भवति। न शास्त्रीयम् अव्ययम् अभिप्रेतम् किं तर्हि नित्यत्वम् अभिप्रेतम्। तत्र नित्याभूत शब्दः अतिक्रांतार्थवाची, अत्र भूत शब्दः नित्या अतिक्रांतार्थवाची वर्तते। नित्येन अर्थेन भविष्यत् वर्तमान प्रतिद्वंदिना संबोधय संबद्धोऽधिक्रियते। अत्र नित्यार्थेन, नित्येन अर्थेन भूत भविष्यत् वर्तमान कालस्य वाचिनः ये शब्दाः सन्ति। अतएव उक्तमत्र नित्यार्थेन तत्र एवं काल विशेष वाचो भविष्यत् स्वभावतः भूते भविष्यति। अत्र अव्यय विषयेपि तथा चिन्तनं संजातं। न वा भूत कारणाधिकारः किं कारणं तद्विधानस्य अन्यत्र अभावात्। तत्र प्रश्नः भवति यदि तर्हि न वेति इति अव्ययम् तदा न वा तद्विधानस्य अन्यत्र अभावात् न वा भूताधिकारेण अर्थात् भूताधिकारस्य तत्र प्रयोजनं नास्ति। किं कारणं प्रयोजनं नास्ति? अत्र तद्विधानस्य अन्यत्र अभावात्, तद्विधानस्य अन्यत्र अभावः वर्तते। येऽपि हि एते इतः उत्तरं प्रत्ययाः शिष्यन्ते। इतः उत्तरं भूते इति सूत्रस्य उत्तरम्। ये प्रत्ययाः शिष्यन्ते अर्थात् उपदिश्यन्ते। तेऽपि एतौ काल विशेषौ न बीयन्ति। तेऽपि ते प्रत्ययाः एतौ काल विशेषौ अर्थात् भूत भविष्यत् काल विशेषौ न बीयन्ति। एवं तात्पर्यं वर्तते। स्वभावतः भूते एव भूत शब्दः वर्तते। एवं तत्र अत्र विचारः अत्र सञ्जातः। एतस्मिन् विषये अग्रे भाष्यकारः एतस्य सर्वस्य विचारस्य तात्पर्यं वदति। अतः उत्तरं पठति। प्रयोजनं कुमारघाती शीर्षघाती आकुहा बिडाला सुत्वानः सुन्वन्तः सुषुपुषो स्नेहः अग्रिमादधानस्य इति वार्तिकं वर्तते। एतस्य वार्तिकस्य व्याख्यानं भाष्यकारः कथयति। भूताधिकारस्य प्रयोजनं, भूताधिकारस्य प्रयोजनं किं वर्तते? कुमारघाती शीर्षघाती आकुहा बिडाला सुत्वानः सुन्वन्तः सुषुपुषः अस्नेहाः अग्रिमाधानस्य। अग्रे तावत् उच्यते एतस्य उदाहरण विषये। यथा कुमारघाती शीर्षघाती, कुमारं हतवान् शीर्षं हतवान् आखुं हतवान्। एवं भूतः बिडालः एवं सुत्वानः सुन्वन्तः सुषुपुषः अनेहाः अग्निम आदधानस्य भूतकाल निवृत्त्यर्थम अत्र भविष्यत् वर्तमान काल संप्रत्ययः वर्तते। अग्रे तावत् एतस्य विषये सम्यक्तया विचारयन् भाष्यकारः कथयति। कुमारघाती शीर्षघाती इति भविष्यत् वर्तमानार्थो भूत निवृत्त्यर्थः। भविष्यत् कालः अपि भवितुमर्हति, वर्तमान कालः भविष्यत् वर्तते। तत्र भूत निवृत्त्यर्थः अत्र विचारः दत्तः वर्तते। आकुहा बिडालः इत्यत्र भविष्यत् वर्तमानार्थः भूत निवृत्त्यर्थः वर्तते। इतरतः
ब्रह्मादि नियमः त्रिषु कालेषु निर्वर्तकः इति विचारितं वर्तते। एवं सुत्वा न सुन्नन्तः यज्ञ संयोगे ग्वनिपः त्रिषु कालेषु शतापवादः मा भूत्। सुत्वान इत्यत्र सुन्वन्तः इत्यत्र यज्ञ शब्दे ग्वनिपः ग्वनिप् बनिप् क्वनिप् एतत् प्रत्ययानि सन्ति। त्रिषु कालेषु शतापवादः, त्रिषु कालेषु अर्थात वर्तमाने भूते भविष्यति कालेषु। एवं अत्र उदाहरण विषय प्रयोजनम् अत्र दत्तं वर्तते। सुषुपूषः इति प्रयोग विषये भाष्यकारः वक्ति नजिंग सर्वकालापवादो मा भूत्। नजिंग प्रत्ययः अत्र सर्वकालापवादः वर्तते, सर्वत्र न भवति। एवं अग्रे तत्र सुपुषः इति विषये अत्र उच्यते नजिंग सर्वकालापवादः मा भूत्। नजिंग इति सर्वकालापवादः यः वर्तते स न भवेत् इति कृत्वा तथा दत्तं वर्तते। अनेह इति वर्तमान काले एव सिद्ध्यति। अन्यत्र अनादन्तः अर्थात अत्र आदन्तः न भवति। आदधानस्य कानश्चानश ताच्छिल्यादिषु सर्वकालापवादः मा भूत्। आदधानस्य कानचः शानच कानचः चानश अत्र कानच प्रत्ययः चानश प्रत्ययः ताल्वादिषु ताच्छिल्यादिषु सर्वकालापवादः न भवति। अग्रिम आदधानस्य इत्येव अन्यत्र तत्र भूते इति विचारः सम्पन्नः। तो इत्थम् अत्र समागतं यद् भूते इत्यस्य अधिकारः अत्र वर्तते। तस्मिन् भूतकाले धातोः विद्यमानात् अत्र प्रत्ययाः एव भवन्ति। ते धातु संबन्धात् भूतकाल तत्र बोधयन्ति इति। एवं भूतः कश्चन विचारः शोभनतया अत्र संजातः। अग्रे अत्रैव भाष्यकारः एतस्य श्रवं विचारं विधाय अग्रे यत् सूत्रं वर्तते ब्रह्म भ्रूण वृत्रेषु किप् तस्मिन् सूत्र विषये विचारं प्रस्तौति। ततः पूर्वम् एतस्य सूत्रस्य किं तात्पर्यं काशिका ग्रन्थे कथितं तत् पूर्वं विचार्यते। अनन्तरं भाष्यदृष्ट्या एतस्य सूत्रस्य विचारः भवति। कर्मणि इति वर्तते। अत्रापि कर्मणि कर्मण्य इत्यस्मात् अत्र कर्मणि इति वर्तते। ब्रह्मादिषु कर्मसु उपदेषु धातोः हन धातोः अत्र किप् प्रत्ययः भवति। यथा ब्रह्म हन्ति इति ब्रह्मा, भ्रूणं हन्ति इति भ्रूणः, वृत्तं हन्ति इति वृत्तः इत्यादि रूपाणि सिद्ध्यन्ति। अत्रापि प्रश्नः भवति पक्षतः एतत् सूत्रस्य का आवश्यकता वर्तते, किमर्थमिदमुच्यते। यतो हि तत्र पूर्वमेव सर्वधातुभ्यः किप् इति सूत्रं वर्तते। सर्वधातुभ्यः किप् स्वतः एव भविष्यति। एतस्य सूत्रस्य पृथक्तया का आवश्यकता वर्तते। यावता सर्वधातुभ्यः किप् विहित एव ब्रह्मादिषु हन्तेः किप् वचनं नियमार्थमत्र वर्तते। चतुर्विधश्चात्र नियमः इष्यते ब्रह्मादिष्वेव हन्तेः नान्यस्मिन् उपपदे। ब्रह्मादिषु उपदेशस्तु हन धातोः एवं अत्र विचारः भवति। किमर्थम् उच्यते यावता सर्वधातुः किप् विहिता ब्रह्मादिषु हन्तेः किप् वचनं नियमार्थं वर्तते। चतुर्विधश्चात्र नियमः। कः चतुर्विध कथं भूता चतुर्विध नियमः। ब्रह्मादिषेव हन्तेः नान्यस्मिन् उपपदे। ब्रह्मादिषु सत्स्वेव हन धातोः अत्र किप् प्रत्ययः भवति। अन्यस्मिन् उपपदे अत्र किप् प्रत्ययः न भवति। एकः नियमः पुरुषं हतवान् इति। ब्रह्मादिषु हन्तेरेव नान्यस्मात्। ब्रह्मादिषु उपदेशे हन् धातोरेव भवति, अन्यस्मात् धातोः न भवति इति द्वितीयः नियमः। ब्रह्माधीतवान् इति। ब्रह्मादिषु हन्तेः भूतकाले एव किप् भवति।
अन्यकाले न भवति नान्य नान्यः प्रत्ययः तथा भूतकाले एव नान्यस्मिन् काले अर्थात वर्तमान काले भविष्यत् काले च तथा न भवति। ब्राह्मणं हन्ति हनिष्यति वा इत्यत्र न भवति। ब्राह्मणः हन्यते यदा एवं भवति तदैव तथा भवति। अग्रे तत्र विचारः भवति एतस्मिन् विषये। अत्रैव तदेतद्वक्ष्यमाण बहुलग्रहणस्य पुरस्तात् अपकर्षणात् लभ्यते। तत्र बहुलं छन्दसि इत्यस्मात् अत्र बहुलग्रहणस्य अत्र सम्बन्धः भवति। तेन एवं भूतः त्रिविधः नियमः भवति। एवं अत्र विचारः जायते। ब्रह्माणं हन्ति हनिष्यति वा तैतद् वक्ष्यमाण बहुलग्रहणस्य पुरस्तात् अपकर्षणात् लभ्यते। अपकर्षणात् अर्थात बहुलं छन्दसि तत्र एतत् सम्बन्धः भवति। एवं भूतः विचारः काशिका ग्रन्थे समागतः। भाष्ये तावत् समीचे विचारः भवति। किमर्थं ब्रह्मादिषु हन्तेः किं विधीयते किं चान्येभ्योऽपि दृश्येत्येव सिद्धम् इति प्रश्नः। अत्र यह विचारः पूर्वम् आगतः काशिकग्रन्थे स विचारः अत्र भाष्येऽपि तथैव वर्तते। वार्तिकग्रन्थः अस्ति ब्रह्मादिषु हन्तेः किं वचनं नियमार्थं वर्तते तथा ब्रह्मादिषु उपदेषु हन्धातोः किं भवति इति विषये नियमार्थः अयं ब्रह्मा। प्रथमः नियमः कः भवति ब्रह्मादिषु एव उपपदेषु सत्सु हन धातोः भूते क्युप यथा स्यात् इति प्रथमः नियमः दर्शयति। तत्र प्रश्नः भवति किम् अविशेषेण सामान्येन भवति वा उच्यते नेत्या उपपद विशेषे एतस्मिंश्च विशेषे उपपद विशेषः अर्थात् ब्रह्म उपपदे अत्र हन धातोः किप् प्रत्यय एवं भ्रूण उपपदे सति एवं वृत्र उपपदे सति एवं तत्र भवति। अथ ब्रह्मादिषु हन्ते णिनि न भवितव्यम् अथवा तत्र ब्रह्मादिषु उपदेशु हन धातुः णिनि प्रत्ययः स्यात् उच्यते न भवितव्यम्। किं कारणम् उभयतो नियमात् अर्थात उभय विध नियमः भवति। उभय विध नियमः कथं भवति ब्रह्मादिषेव हन धातुः भूतेः किं भवति ब्रह्मादिषु एव पदेषु हन धातुः किं भवति किवेव हन्ते भूते ब्रह्मादिषु अर्थात ब्रह्मा तत्र क्यु प्रत्यय एव हन धातुः भूते ब्रह्मादिषु पदेषु भवति। एवं नैव त्रयः नियमाः अत्र दर्शिताः वर्तन्ते। अग्रे तत्र वार्तिककारः कथयति तथा च उत्तरस्य वचनार्थः एवं च कृत्वा उत्तरस्य योगस्य वचनार्थम उपपन्नः भवति। पूर्वस्य उत्तरस्य योगस्य अत्र उत्तर योगः वर्तते बहुलं छन्दसि इति वर्तते तत्रापि एतस्य योगस्य अनुवृत्तिर् भवति। एवं च कृत्वा उत्तरस्य योगस्य वचनार्थम अत्र उपपन्ना भवति बहुलं छन्दसि इति। अत्र यो मातृहा पितृहा भ्रातृह एवं भूताः प्रयोग अत्र निष्पद्यन्ते न च भवति अमित्रघातः अमित्रघातः इत्यत्र न भवति। एवं एतत् सूत्रस्य व्याख्यानं संजातम्। अग्रे तत्र सूत्रमस्ति कर्मणीनि तत्र विक्रियः कर्मणीनि विक्रियः इति सूत्र विषये कर्मणि निर्विक्रियः इति सूत्र विषये अत्र कथयति काशिकाकारः कर्मणि उपपदे विपूर्वात् क्री धातोः इनिः प्रत्ययः भवति इति सूत्रार्थः। कर्मणि इति वर्तमाने पुनः कर्म ग्रहणं कर्तुः कुत्सा निमित्ते कर्मणि यत् कर्तुः कुत्सा निमित्ते कर्मणि यथा स्यात् कर्म मात्रे मा भूत् यथा सोम विक्रयी सोमं विक्रीणाति सोम विक्रयी रसं विक्रीणाति रस विक्रयी उभयत्र अत्र इनि प्रत्ययः
सोम इति रस इति कर्मणि उपदेशति इह न भवति धान्य विक्रायः अत्र न भवति। एवं एतस्य सूत्रस्य कर्मणि निर्विक्रियः इत्यस्य व्याख्यानं भवति। एतस्मिन् विषये तत्र भाष्यकारः कथयति कर्मणि कुत्सिते अर्थात कुत्सिते कर्मणि एव एतस्य सूत्रस्य विचारः भवति। यत्र कुत्सा नास्ति तत्र भवति। यथा धान्य विक्रायः अत्र अनेन सूत्रेण अत्र इनि प्रत्ययः न भवति अपितु अत्र अण प्रत्ययः जायते इति कथनं वर्तते। अग्रे तावत् सूत्रं वर्तते अन्येष्वपि दृश्यते। अन्येष्वपि दृश्यते इति सूत्रविषये अत्र भाष्यकारः प्रतिपादयति। अन्येषु उपपदेषु कारकेषु जनेर ड प्रत्ययः दृश्यते सप्तम्याम इत्युक्तं वर्तते असप्तम्यामपि दृश्यते न जायते इत्यजः द्वौ जातौ इति द्विजाताः दृज्जाताः एवं रूपेण तित्राः। एवं अत्र एतस्य व्याख्यानम् अत्र वर्तते। तत्रैव पंचम्याम् अजातो इत्युक्तं जातौ अपि दृश्यते ब्राह्मणजः धर्मः क्षत्रियं युद्धम् उत्सर्गे संज्ञायाम् इत्युक्तम् अत्र। एवं अत्र पंचम्याम् अजातो इत्युक्तं पंचम्याम् अजातो तो जातौ अपि दृश्यते ब्राह्मणजो धर्मः क्षत्रियजं युद्धम् अत्र अजाति विषये भवति। उपसर्गे संज्ञाम् इत्युक्तं वर्तते असंज्ञामपि दृश्यते अभिजाः परिजाः केशाः एवं अत्र उपसर्गे संज्ञाम् इत्युक्तं असंज्ञामपि दृश्यते। एवं अनः कर्मणि इत्युक्तं अकर्मण्यपि दृश्यते अनुजातः अनुजः अपि शब्दः सर्वोपाधिभ्य विचारार्थः वर्तते केऽपि अव्ययम् इत्युक्त्वा तत्र किं भवति उच्यते अत्र अनः कर्मणि इत्युच्यते अकर्मण्य विजायते अनुजातः अनुजः इति। अपि शब्दः सर्वोपाधिभ्यो विचारार्थः अत्र वर्तते। तेन धात्वन्तरादपि भवति कारकान्तरे भवति परितः खातः परिखाः आखाः इति समेपि वर्तन्ते। इत्थं तेन एतस्य सूत्रस्य प्रयोगः अत्र दर्शितः अनेन यत् अपि शब्दः सर्वोपाधिभ्यो विचारार्थः तेन धात्वान्तरादपि भवति कालान्तरेपि यतः परिखः खातः परिखाः जाताः एवं अत्र विचारः एतस्य भवति। भाष्यग्रन्थे तद् अधिकः विचारः नास्ति। अन्यो विदृश्यते च अन्येभ्यो विदृश्यते इति वक्तव्यम्। इहापि यथा स्यात् आशा उखा परिखा एवमेव केवलं विचारः अत्र एतस्य वर्तते। अग्रे सूत्रमस्ति निष्ठा इति सूत्रम्। निष्ठा इति प्रसिद्धं सूत्रम्। अत्र एतस्य विषये अत्र काशिकाकारः प्रतिपादयति। तत्तवतु निष्ठा इत्युक्तं स निष्ठा संज्ञकः प्रत्ययः भूते भवति कृतं कृतवान् भुक्तं भुक्तवान्। अर्थात तवतु निष्ठा इत्युक्तं वर्तते सः निष्ठा संज्ञकः प्रत्ययः या निष्ठा संज्ञकः प्रत्ययः यः भवति सा भूतकाले एव भवति। कृतम् इति कृतवान् इति भुक्तम् इति भुक्तवान् इति। अग्रे तावत् काशिकाकारः प्रतिपादनं कथयति निष्ठायाम् इतरेतराश्रयत्वात् अप्रसिद्धिः संज्ञायाम् तु भाव्येते सतोः चानयोः संज्ञा भाव्यम् एवं रूपेण अत्र यतोहि तत्र संज्ञायां माने संज्ञा यदा एतेषां निष्ठा इति संज्ञा भवति तदा तत्तवतु अनयोः विधानं भवति
विद्यमानयोः तवतु इत्यनयोः अत्र निष्ठा संज्ञा भवति। एवं भूतः अत्र इतरेतराश्च दोषः समायाति, किन्तु अत्र समादधाति, एषः दोषः नास्ति। भावनी संज्ञा विज्ञास्यते, स भूते भवति, यस्य उत्पन्नस्य निष्ठा इति संज्ञा जायते, सामर्थ्यात् तत्तरो विधानमेतत्। एवं अत्र प्रतिपादितम्। अत्र काशिका ग्रंथे यादृशं व्याख्यानं संजातं तथैव अत्र विचारः वर्तते। निष्ठा इति सूत्रे भाष्यग्रंथे निष्ठायाम् इत्येतस्य अप्रसिद्धिः, निष्ठायाम् इत्येतस्य अप्रसिद्धिः स्यात्, अर्थात् ततोऽन्याश्रय दोषः स्यात्। कथम् अन्योन्याश्रय दोषः भवति? यतो यदा तत्तवतोः अत्र विद्यमानता स्यात् तदा अनयोः अत्र निष्ठा इति संज्ञा भवेत्। यदा निष्ठा इति संज्ञा भवेत् तदा अत्र अनयोः उपस्थितिः स्यात्, तो संज्ञा तत्तवतु भाव्येते, तदेतदेशाय भवति। इतरेतर श्रेणिज कार्याणि न प्रकल्पन्ते। अत्र दुर्वाक्तत्वतु ग्रहणं, दुर्वाक्तत्व ग्रहणं भवति, तवतु भूते तवतु निष्ठा। अत्र एवं करणीयं। तवतु भूतकाले तवतु जनयोः विधानं भवति, भूतकाले विधान तत्र विहितयोः तवतु इत्यस्य निष्ठा इति संज्ञा भवति। उच्यते यदि पुनः यहैव निष्ठा संज्ञा अपि उच्येत तवतु भूते ततो निष्ठा अक्तवतु निष्ठा संज्ञौ भवतः इति, तर्हि किं भवेत्? तत्र किं कृतं भवति? द्वितवतु ग्रहणं न कर्तव्यं भवति। एवमपि तौ इति वक्तव्यं स्यात्। वक्ष्यति हेतत् तौ सत् इति, तौ यथा लिखितं वर्तते तौ इत्यत्रापि भवेत्। तौ इति वचनम् असंसर्गार्थं वर्तते इति। असंसक्तयोर्भूतकाले नक्तवतो निष्ठा संज्ञा यथा स्यात्। इमिदा इति मिन्नः ईक्षिदा क्षीणः एवं रूपेण एतयोः अत्र विचारः संजातः। यतो हि एतस्य सूत्रस्य व्याख्यानं बृहद् वर्तते, अतः अद्य अत्रैव विरम्यते। अग्रे एतस्य व्याख्यानं भविष्यति। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।